विष्णु गुरुदेवो महेश्वर गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। श्री राजयोगी गुरु शिष्यं नित्यानंद ब्रह्मा विद्या संप्रदाय कर्तृभ्यो वंश ऋषिभ्यो महाभ्यो नमो गुरुभ्यो सर्वोपरहित प्रज्ञान गणपत्यगतो ब्रह्मयां श्री पदार्थ रहित श्री ब्रह्म विद्या गुरु विष्णु सूर्यं श्री यज्ञवल्क्यं जनकं सुकांत सान्दीपमिशं कृष्णाचार्यं वंदे गुरुने गुरुपादकान्तं श्रीधर स्वामिं नित्यं बोधाकारमं भावातीर्थं मा वंदे सुगन्धनायक निर्मलं वंदारु जनमन्दारं वंदे निरन्तरं रामुडु वंशं दुर्गं शिवरामैक दीक्षितं यस्य बोधोदय सर्वं ब्रह्मवेदमभिमते शिवराम विधिख्यातं तदयुतं वास्मे कामादि पुरंदरं पारुलामृतसागरं शम्बलोर्यापलावाचरं वन्दे मा गुरुं श्रीमत्काशीरामन्याभिचन्द्रमनोहरं नित्यानन्दं वन्दे सीतारामगुरुं परं श्रीमत्कर्णिकं महागुणनिधं पूर्णपदावासुरं निर्गन्धविशेषकाममं नित्यानन्दमयं निर्मतुल निर्वक्तकर्मादिकं श्रीकृष्ण गुरुं भजे मनिशिष्ट संतोषेनं नित्यं सामभावमतुल्यतं वृन्दातीतं परमकल्याणतत्त्वविदे ब्रह्मानन्दमयं सुबोधनिलयं स्वानन्दभावं सदा श्रीमद्भागवतं श्रीकृष्णचन्द्रं भजे श्रीगोत्र कलशाम्बिधि पूर्णचन्द्रं श्रीकृष्णपादकमलामृतपानवृन्दं श्रीपीलुकान वंशाम्बुधि पारिजातं श्रीलक्ष्मणार्यमनीषं भजामि अचलपूर्ण केवलात्मस्वरूपदीपकं पीलुकान लक्ष्मणार्यदेशिकेन्द्रकारणं वृणावृत्ति सचितार साधुमार्तवर्धनं सच्चिदानंद वेंकटेश्वर सद्गुरुं भजामि वेंकटेश्वर पादारविन्दामृत सायनं निबन्धनं मनोरञ्जनं हनुमन्तं गुरुं भजे वेदशास्त्र विधिज्ञातं पूर्णबोधोपदेशितं सुगुणाकारं दयानन्दं राजयारं गुरुं भजे अद्वैतरहित सिद्धान्त भ्रान्तिरहितोपदेशिका పొన్నాల రాజయోగేంద్ర సద్గురుదే నమో నమః ద్వయాత్మదోషరహిత కేవలాత్మ స్వస్వరూపకం భూమానందాన్మయాలి పాదకమల సేవకం పూర్ణబోధ సజ్జితార రాజయోగ వర్తనం దయానంద రాజయోగ సద్గురుం భజామి పొన్నాల వంశ కలశాంబులి కైరవ్యాప్తం పూర్ణం దయానిధి మనదగునైక దేశం రాజాదిరాజమకటాంచిన రత్న సేవం श्रीराजयोगी गुरु मंत्र तो नमामि श्रीराजयोगी गुरु शिष्यं निजानंद दीक्षितं गुडिस नरसिंह योगी नामांकितं सद्गुरुते नमो नमः असद्गुरु समारंभं कृष्ण सान्दीपं मध्यमं श्री महाविष्णु पर्यन्तं वन्दे गुरु परम्परं ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्ति गन्धातीतं तन्मसस्यं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं निर्मलं अचलं सर्वदि साक्षिभूतं भावातीतं त्रिगुणरहितं सद्गुरुदेव नमो नमः।